अस्माकं पञ्चमपरिच्छेदस्य प्रारम्भः आसीत्। अथ केयम् अभिनवा व्यञ्जनानामवृत्तिरित्युच्यते। वृत्तीनां विश्रान्तेरभिधा तात्पर्यलक्षणाख्यानाम् अङ्गीकार्या तुर्यावृत्तिः बोधे रसादीनां। रसादीनां बोधे रस भाव भावाभासादीनाम् इत्यर्थः। अष्टौ प्रकाराः ये सन्ति रसस्य, तेषां बोधे प्रतिपादनस्य विषये तुर्या चतुर्थी वृत्तिः अङ्गीकार्या भवति। एतदस्माभिः पूर्वं दृष्टमासीत्। अस्य विवरणं करोति अभिधायाः संकेतितार्थमात्रबोधनविरतायाः न वस्त्वलङ्कार रसादि व्यङ्ग्यबोधने क्षमत्वं न च संकेतितो रसादि। एकैकमिदानीं विवृणोति। अभिधा तात्पर्यलक्षणाख्यानां वृत्तीनां विश्रान्तेः परं चतुर्थी वृत्तिः अङ्गीकरणीया इति कथने किं स्वारस्यमस्ति, अन्तःसारभागः कः अस्ति इति दर्शयति। अभिधा संकेतपुरस्सरम् अर्थं प्रतिपादयति। तमर्थं प्रतिपाद्य सा विरता भवति। तदेव सः कथयति अभिधायाः संकेतितार्थबोधनविरतायाः। संकेतितम् अर्थं प्रतिपाद्य सा विरता भवति, अन्यमर्थं न प्रतिपादयति। विरतायाः तस्याः वस्त्वलङ्कारादि व्यङ्ग्यप्रतिपादनसामर्थ्यं न भवति। ध्वनौ भेदत्रयम् अङ्गीकृतमस्ति खलु। वस्तुध्वनिः, अलङ्कारध्वनिः, रसध्वनिः। तेषां प्रतिपादने तस्याः सामर्थ्यं न भवति कृतकार्यत्वात्। कृते कार्ये क्षीणत्वात्। यदा कार्यं कृतं तदा सा क्षीणा भवति। स्वमर्थं प्रतिपाद्य विरता। न वस्त्वलङ्कार रसादि व्यङ्ग्यबोधने तस्याः क्षमत्वम्। क्षमत्वं नाम सामर्थ्यम्, अर्हता न भवति। भवतु इति आग्रहेण वक्तुं न शक्यं। कुतः? न च संकेतितो रसादिः। रसादिः अर्थः यः अस्ति सः संकेतितार्थः न भवति। गतोस्तमर्कः इति वाक्ये प्रयुक्ते सति संध्यावन्दनं कुरु इत्यादयः ये अर्थाः स्फुरन्ति ते अर्थाः तत्शब्दसमूहस्य संकेतिताः अर्थाः न भवन्ति। गतः अस्तम् अर्कः संकेतितार्थः न भवति। गतः यातः अस्थम् अगोचरताम् अर्कः रविः सूर्यः। सर्वेपि शब्दाः संकेतानुसारेण स्वं स्वम् अर्थं प्रतिपाद्य विरताः जाताः सन्ति। संध्यावन्दनं कुरु इति अर्थः कया वृत्त्या लभ्यते? संध्यावन्दनं कुरु इति अर्थः नास्ति इति वक्तुं न शक्यं। सूर्यः अस्तं प्राप्तवान् इति वाक्यप्रतिपादनेन वक्ता यः अस्ति सः संध्यावन्दनं कुरु इत्याकारकम् अर्थं प्रतिपादयन्नस्ति। तेन अर्थेनैव व्यवहारः बालकस्य। सः अर्थः न स्फुरति इत्याग्रहः अपि दुश्यकः अत्र। तिरस्कारः कर्तुं न शक्यः इति भावः। व्यङ्ग्यार्थ एव नास्ति इति वक्तुं न शक्यं। गतः अस्तम् अर्कः। ब्रह्मचारिणमुद्दिश्य गुरुः उक्तवान् गुरुकुले गतोस्तमर्कः संध्यावन्दनं मया करणीयमिति ज्ञात्वा गच्छति बालकः। संध्यावन्दनं कुरु इत्याकारकः अर्थ एव तत्र विवक्षितः।
किन्तु भिन्नशब्दाः प्रयुक्ताः तेषां शब्दानां सन्ध्यावन्दनं कुरु इत्याकारके अर्थे नास्ति संकेतः। संकेतः नास्ति चेत् वाच्यवृत्तिः नैव प्रवर्तते, अभिधा न प्रवर्तते। अभिधेयः सः अर्थः इति आग्रहः अत्र नैव शक्यः, न च संकेतितो रसादिः। तार्किकादीनां शाब्दबोधप्रक्रियायाम् अयमेव दोषः अस्ति। शाब्दबोधे अयं क्लेशः अस्ति, एतत् कोऽपि नैव चिन्तयति। पश्यन्तु, वैयाकरणा भवन्तु, नैयायिका वा भवन्तु, अन्ये शास्त्रधुरन्धराः ये केऽपि स्युः, शाब्दबोधप्रक्रिया शाब्दबोधप्रक्रियां प्रदर्शयन्ति। रामः ग्रामं गच्छति इत्यत्र तार्किकाः उक्तवन्तः ग्रामगमनानुकूल कृतिमान् रामः इति सिद्धम्। गतोस्तमर्कः इति प्रयोगे किं स्यात्? अस्तगमनानुकूलकृत्याश्रयः अर्कः इति वक्तव्यं नैयायिकमते। तर्हि सन्ध्यावन्दनं कुरु इति अर्थः तव बैग् मध्ये स्थाप्यते वा? कुत्र स्थितः सः अर्थः? अर्थेव नास्ति इति प्रत्याख्यातुं न शक्नोषि। कुतः? तेन अर्थेनैव व्यवहारात् लोके व्यवहारचालकस्य अर्थस्य प्रत्याख्यानं न शक्यम्। लाक्षणिकः अर्थः इत्यस्तु लक्षणायाः प्रवृत्तौ बीजं न विद्मः। सूर्यः अस्तं गच्छन् अस्ति साक्षात् दृश्यमानं, बाधः नास्ति मुख्यस्य अर्थस्य। तर्हि शाब्दबोधप्रक्रियायां व्यङ्ग्यार्थः नान्तर्भवति। अस्य भावः शब्दस्य अर्थप्रतिपादनप्रक्रियां भवन्तः नैव जानन्ति। विद्वांसः सन्ति न जानन्ति। स्वगोष्ठ्यां प्रतिपाद्यते चेत् नाङ्गीक्रियते। आलङ्कारिकाणां गोष्ठीम् आगत्य प्रतिपादयन्तु, ध्वनिकारस्य गोष्ठीम् आगत्य प्रतिपादयतु। शिष्याणां पुरस्तात् न, आलङ्कारिकाणां पुरस्तात् प्रतिपादयतु। रसादीनां बोधे तुर्यावृत्तिरङ्गीकार्या दर्पणकारः बहु स्ट्राङ्ग् उक्तवान्। सर्वे विद्वांसः किन्तरे बहु किमपि कथयति, बहु कथयति, तूष्णीं स्थिताः। रसादीनां बोधे वस्तुरूपध्वनेः अलङ्काररूपध्वनेः रसस्वरूपध्वनेश्च प्रतिपादने तुर्यावृत्तिरङ्गीकार्या भवति। सम्यक् उक्तं। न हि विभावाद्यभिधानम् एव तदभिधानम्। विभावः नाम भवद्भिः जायते। विभाव अनुभाव व्यभिचारी संयोगात् रसनिष्पत्तिः। अर्थात् कविः लोके स्थितानेव पदार्थान् वर्णयति। कविशब्देन उपस्थाप्यमानाः लौकिकाः पदार्थाः ये सन्ति तेषां विभावादिः इति नाम। पदार्थाः इति नामकरणं नास्ति, विभावादिः तेषां वर्णनं करोति कवि इत्यर्थः। कविप्रतिभाविष्करणात् लौकिकत्वं न भवति तेषाम् इति हेतोः विभाव इति शब्दप्रयोगः कर्तव्यः। एवं शब्दप्रयोगः न क्रियते चेत् करुणादि प्रसंगे संतोषः कुतः इति प्रश्नः दुरुत्तरः स्यात्। लौकिकत्वं स्वीक्रियते चेत् रामः स्वपत्नीं त्यक्तवान्, नाटकं प्रदर्शितं, नाटकं बहु सुन्दरम् इति उक्तवन्तः सर्वे। सुन्दरम् इत्युक्तवन्तः भ्रान्त्या उक्तवन्तः वा न, विवेकिनः एव दृष्ट्वा उक्तवन्तः। सुन्दरं कृतं, सुन्दरमस्ति एतत्, सर्वं दुःखम् अश्रुपातः सर्वं प्रतिक्षणं दृश्यते, बहु सम्यक् कृतं।
हरिश्चन्द्रस्य दुःखं दृष्टो सम्यक् कृतवान्। लोके कश्चन तादृशं दुःखम् अनुभवन् अस्ति चेदो सम्यक् दृश्यते इति व्यवहारः न भवति। तर्हि कविशब्दोपस्थापितस्य पदार्थस्य लौकिकत्वं न, आनन्दोत्पादकत्वात्, आनन्दमात्रोत्पादकत्वात्, आनन्द एव लब्धः इति कुतः उच्यते? पुनः तत्र प्रवृत्तेः करुणात्मकदृश्यं पुनः द्रष्टुमिच्छति भावुकः। नाटकं तादृशम् आगतं चेत् पुनः द्रष्टुमिच्छति। तेनैव ज्ञायते पूर्वं दुःखं नानुभूतम्, आनन्दे एव अनुभूतः, अनुभूतिकारणात् पुनः तादृशप्रसङ्गे प्रवर्तते। विभावशब्दस्यैव वैशिष्ट्यमस्ति, विशिष्टतया एव भाव्यते, लौकिकत्वेन न भाव्यते। विभावः कविवर्णितपदार्थः, तेषां कथनम्, अभिधानम्, अभिधया निरूपणं। वृक्षो वर्ण्यते चेत् इदानीं वृक्षः विभावः, वृक्षः इति शब्दप्रयोगेण तस्य इदानीम् अभिधानं जातम्। अभिधानमेव ध्वनेरभिधानं न भवति। तदेव तेन उक्तं, न हि विभावाद्यभिधानम् एव तदभिधानं, रसादीनां कथनं न भवति। तस्य तद् एकरूप्यानङ्गीकारात्, विभावादिरूपत्वेन तस्य अनङ्गीकारात्। रसस्य अंगीकारः तथा न कृतः, स्थायिभावो रसस्मृतः इत्युक्तम्। विभावादिभिरभिव्यज्यमानः स्थायिभावो रसः इत्युक्तम्। यत्र च स्वशब्देनाभिधानं तत्र प्रत्युत दोष एवेति वक्ष्यामः। बहु सम्यक् उक्तं, बहु सम्यक् प्रतिपादितं। यत्र शृङ्गारादीनां स्वशब्देन प्रतिपादनं भवति तत्र दोषः इत्युच्यते। शृङ्गारात्मक विभावः वर्णनीयः, न तु तस्य शब्दप्रयोगः न कर्तव्यः। दोषः इत्युच्यते। शृङ्गारमयं दृश्यं वर्णयन् कविः अत्र शृङ्गारमनुभवति इति न वक्तव्यं, तेन न वक्तव्यं तथा। स्वशब्दवाच्यत्वं दोषः। स्वशब्देन यदा उच्यते तदा दोषः भवति। तस्मात् स्वशब्दवाच्यत्वं मूर्खत्वादय इव इति प्रथमपरिच्छेदे उक्तवान्। अहं पंडितः, अहं श्रेष्ठः, अहं तादृशं ग्रन्थं कृतवान्, ईदृशं ग्रन्थं कृतवान् इति कश्चन आत्मानं स्वशब्दैः एव प्रतिपादयति चेत् सम्यक् नास्ति खलु अयम् इति लोके उच्यते। यदि तस्य प्रवृत्त्या एव तस्य पाण्डित्यं, महाकार्यकर्तृत्वम् इत्यादिकं द्योत्यते, एवं श्लाघ्यः इत्युच्यते लोके। स्वशब्दवाच्यत्वं मूर्खत्वादय इव दोषः। स्वशब्देन प्रतिपाद्यते चेत् पुनः तत् न प्रकाश्यते च। शृङ्गारः इति शब्दप्रयोगेण शृङ्गारानुभवः न भवति, करुणरसानुभवः न भवति। तेनैव ज्ञायते सः केवलं शाब्दबोधः न। अनुभवः शब्दप्रतिपाद्यः न, अनुभवः शब्देन अभिव्यञ्जनीयः। अन्यथा दुःखं स्यात् इदानीं न भवति। अभिव्यञ्जनप्रक्रिया इति काचिदस्ति इति अङ्गीकरणीयम् आपतति यदि स्वानुभवः सम्यक् उपलक्ष्यते। अनुभवं विना उच्छृङ्खलतया किमपि प्रतिपाद्यते इति प्रतिपादयतु नाम धीराणां व्यवहारः इति न गण्यते। अनुभवपुरस्सरं प्रतिपादयति।
तदेव उक्तं ते यत्र च स्वशब्देनाभिधानं तत्र प्रत्युत दोष एव इति वक्ष्यामः अग्रे। सप्तमपरिच्छेदे दोषप्रकरणम् इति भवति। तत्र स्वशब्दवाच्यत्वं दोषः रसस्य। पश्यन्तु, कुमारसम्भवे कश्चन श्लोकः अस्ति। अथ विश्वात्मने गौरी षष्ठ परिच्छेदे सर्गे अस्ति। शिवः पार्वतीं प्रति प्रामिस् कृत्वा गतवान्, अन्तर्हितः। परिणयम् अहं करिष्यामि इत्युक्त्वा निर्गतः। हिमालयस्य कन्या पार्वती। शिव एव स्वयं गत्वा कन्यां प्रददातु इति तं प्रष्टुं नार्हति। कं प्रष्टुं? हिमालयं प्रष्टुं नार्हति। तस्मात् मध्ये किं कृतवान्? सप्तर्षीन् मीडियेटर्स् रूपेण तत्र सः स्वीकृतवान्। सप्तर्षयः गत्वा कन्यां पृष्टवन्तः, शिवः एवमस्ति, तव कन्यापि एवमस्ति, तयोर्मध्ये परिणयः कार्यताम् इत्यादिकम् उक्तवन्तः। शिवस्य महात्म्यमपि सम्यक् प्रतिपादितवन्तः। प्रसङ्गः सम्यक् अस्ति। तत्र शिवस्य गुणान् वर्णयन्ति स्म महर्षयः, सप्तर्षयः। हिमालयः पुरस्तादस्ति, विनीतः महान् जनः हिमालयः। तस्य पार्श्वे एव तस्य प्रियकन्या अस्ति। शिवस्य महात्म्यवर्णनं कृतं। तादृशाय शिवाय तव कन्या देया इति अस्माकं प्रार्थना इत्यादि, विश्वकल्याणाय। तदा कालिदासः कञ्चन श्लोकं कृतवान्। एवं वादिनी देवर्षौ पार्श्वे पितुः अधोमुखी लीला कमलपत्राणि गणयामास पार्वती। देवर्षिर्नाम तत्र अत्रिः, अत्रिमहर्षिः। अत्रिमहर्षिः अत्रौ एवं वादिनी इत्थं भाषमाणे सति पितुः पार्श्वे स्थिता पार्वती, पार्श्वे पितुः अधोमुखी भूत्वा स्थिता सा लीला कमलपत्राणि गणयामास। लीलार्थं क्रीडार्थं स्वीकृतं कमलं यत् आसीत् तस्य पत्राणि गणयामास एव इति वर्णयति। वाक्यान् श्रुत्वा पार्श्वे एवं स्थित्वा एवं एकं द्वे त्रीणि, एकं द्वे त्रीणि एवं गणयति। इत्येतावन्मात्रं कालिदासः वर्णयति। तस्याः शिवे महान् अभिलाषः अस्ति, प्रकटीकर्तुं न शक्नोति, लज्जा उत्पन्ना अस्ति। महान् अभिलाषः अस्ति, लज्जाप्युत्पन्ना अस्ति सम्प्रति, किन्तु मम तत्र अङ्गीकारादिकम् अस्ति इति वक्तुं न पारयति। किन्तु किमपि एक्शन् स्वयं सञ्जातं, नेचुरली सञ्जातं, 1 2 3 4 इति। एवम् एक्शन् वर्णनेन कालिदासः तादृशं भावम् अभिव्यञ्जयति। सहृदयाः स्वयं जानन्ति एतत् सर्वम्। यदि तार्किकश्चेत् न जानीयात् कदाचित्। कमलपत्राणि गणिते पृथिवीत्वमपि अस्ति, पृथिवीत्वमस्ति, तदपि एवं चिन्तयेत् सः। लीला कमलपत्राणि गणयामास पार्वती। अभिव्यञ्जक पदार्थ प्रतिपादनेन ईदृशानाम् अर्थानां प्रतिपादनं भवति। अभिधायक शब्दानाम् उपस्थापनेन तादृशानाम् अर्थानां प्रतिपत्तिः न भवति। व्यञ्जक शब्दार्थानां प्रतिपादनेन तादृश अर्थानां प्रतिपत्तिः शक्या।
तदेव तेन उक्तं स्वशब्देनाभिधानं तत्र प्रत्युत दोष एव इति वक्ष्यामः। तत्र यदि कालिदासः लज्जामनुभवन्ती अस्ति इति कथयति चेत् लो भवति, तत् व्यङ्ग्यस्तरे भवेत्। एतस्य स्पष्टम् अनुभवः अस्माभिः कुत्र अनुभूयते? जोक् इत्यादिकम् उच्यते तत्र स्पष्टतया अनुभूयते। जोक् मध्ये यः व्यङ्ग्यार्थः भवति सः व्यङ्ग्यार्थः यदि पुनः शब्देन स्पृश्यते तर्हि गतम्। इण्ट्रेस्ट् एव गतं। कदाचित् तथा भवति, श्रोता हे किं किं त्वया किमुक्तं वदतु वदतु न ज्ञातम् इति पृच्छति, तदा एवम् इति वक्तुम् उद्युक्तः स्वारस्यमेव नाशयति। व्यङ्ग्यात्मना प्रतिपाद्यमानस्य एव अर्थस्य तादृशचमत्कारजनकत्वम् अयम् अनुभवः सहृदयानाम्। अभिधायकशब्दः प्रयुज्यते वा? स्वारस्यं न भवति। प्रतिपादयितुं शक्य, स्वारस्यं न भवति वस्तुरूपध्वनिः। क्वचिच्च शृङ्गाररसोऽयम् इत्यादौ स्वशब्देनाभिधाने अपि न तत्प्रतीतिः। शृङ्गाररसोऽयं करुणरसः अत्र मया वर्णितः इति कथ्यते चेदपि करुणानुभवः शृङ्गारानुभवः न भवति। स्वशब्देन प्रतिपाद्यः न भवति सः, व्यञ्जकपदार्थेन गम्यः। पार्थक्यं महदस्ति। तस्य स्वप्रकाशानन्दरूपत्वात्। स्वप्रकाशानन्दरूपः कः? रसः। स्वप्रकाशानन्दरूपः स्वयं प्रकाशते दीपादिवत्, स्वयं प्रकाशते। तत्र सूर्यः इति स्वीक्रियते चेत् सम्यक् भवति। मणिप्रदीपः इति पूर्वकाले वर्तते स्म, इत्युक्ते मया तु तादृशं वस्तु न दृष्टमस्ति। मणिप्रदीपः स्वयं ज्वलति, स्वयं प्रकाशवान्। सर्पस्य फणायां वर्तते इत्युक्ते मणिः वर्तते इति स्वयं प्रकाशते, केनचित् ज्वालनं न क्रियते। सूर्यः अस्माभिः इदानीं साक्षात् द्रष्टुं शक्यः अस्ति। सूर्यः मेघैः आच्छन्नः कदाचित् अस्ति चेत्, मेघैः आच्छन्नः अस्ति चेत् वायुना मेघानाम् अपसारणे कृते सति स्थित एव सूर्यः विद्यते, न उत्पाद्यते। सूर्यः उत्पादयितुं न शक्यः। आनन्दः अपि तथैव स्वप्रकाशः, स्वयं प्रकाशनशीलः। प्रकाशने बन्धकं यदस्ति, प्रतिषेधकं यदस्ति, तस्य दूरीकरणेन तत्र स्थितः अर्थः स्वयं प्रकाशते। आनन्दो नाम तादृशः स्वप्रकाशशीलः। शब्देन ज्ञाप्यः न भवति। आनन्दः शब्दज्ञाप्यः न, शब्दाभिव्यङ्ग्यः। कुतः तथा उच्यते? पश्यन्तु, भवतः मुखे कलङ्कः अस्ति कश्चन इति मया उच्यते, स च अर्थः शब्देन ज्ञाप्यः। भवान् कदाचित् सन्तुष्टः आसीत् कस्मिंश्चित् दिने, मया उच्यते भवान् सन्तुष्टः अस्ति। अहं जानामि, भवान् कथयति अहं जानामि, अहं सन्तुष्टः इति अहं जानामि। मम सन्तोषः स्वानुभवसिद्धः, शब्दज्ञाप्यः न। बहु सिम्पल् थिङ्किङ्ग् एतत्, किन्तु तार्किकादयः नाङ्गीकृतवन्तः। दर्पणकारः भाषणं यदा प्रारब्धवान्, मम कार्यमस्ति तदस्ति तदस्ति उक्त्वा पृष्ठतः गच्छन्तः सन्ति, उत्तरदानं न शक्यम्। तेषां किमपि प्रतिपादनं तत् साहित्ये भवति, अस्माकं न भवति, गता। दर्पणकारः सामान्यः न, 18 भाषा वार विलासिनी भुजङ्गः। स्वप्रकाशानन्दः अस्ति
रसः। सामान्यतः लोकेपि हर्षः इति यदुच्यते अस्माभिः स्वप्रकाशः। शब्देन ज्ञाप्यः न, आनन्दः न ज्ञाप्यः। आनन्दः मम अस्ति इति अन्येन ज्ञापनीयं तत्र किमपि नावशिष्टं जगति। भवान् सुखी अस्ति, हो अहं सुखी अस्मि वा, हाँ भवतु भवतु, एवं नास्ति। भवतः मुखे कलङ्कः अस्ति, ज्ञापनीयः अयमर्थः शब्देन। अभीतान्वयवादिभिरङ्गीकृता तात्पर्याख्यावृत्तिरपि संसर्गमात्रे परीक्षीणा न व्यङ्ग्यबोधिनी। मीमांसकाः केचन शल्यम् एवमेवं कुर्वाणाः आसन्। अस्माकं तु खण्डनं तात्पर्यवृत्त्या बोध्यते। यत्परशब्दः सः शब्दार्थः इति नयेन तात्पर्यवृत्तिः। किन्तु तात्पर्यवृत्तिः कुतः अङ्गीकृता अस्ति? तात्पर्यवृत्तेरङ्गीकारस्य कारणं किं? प्रतिशब्दम् अभिधाः भिन्नाः भवन्ति। रामो वनं गच्छति इत्यत्र रामशब्दे भिन्ना अभिधा, वनशब्दे भिन्ना अभिधा, गच्छति इति शब्दे भिन्ना अभिधा भवति। अभिधा भिन्ना इत्यङ्गीकरणीयं, यतोहि सर्वेषामेव शब्दानां भिन्नः स्वीय एव अर्थः इति अस्ति व्यवहारः। अभिधापि भिन्ना स्यात्, तत्प्रतिपादनक्रिया भिन्ना एव स्यात्। तर्हि सर्वेपि शब्दाः स्वं स्वम् अर्थं प्रतिपाद्य स्थिताः, तदा वाक्यार्थस्य निष्पत्तिः कथम् इति प्रश्ने सति तात्पर्यवृत्तिः इत्यस्तु इति ते उक्तवन्तः स्वशास्त्रे मीमांसकाः। किमर्थं स्वीकृतवन्तः? अभिधया प्रतिपादितानाम् अर्थानां वाक्यार्थरूपेण संयोजनार्थम् अङ्गीकृतवन्तः। संयोजनार्थं, पृथगर्थ प्रतिपादनार्थं न। गतोस्तमरकः इत्यत्र संध्यावन्दनं कुरु इति यः अर्थः लभ्यते सः वाच्यार्थात् भिन्नः। वाच्यार्थवाक्यार्थे न अन्तर्भवति सः अर्थः। वाच्यार्थवाक्यकुक्षौ नैव अन्तर्भवति। वाच्यार्थस्य संयोजनार्थमङ्गीकृता तात्पर्यवृत्तिः। किं करोति सा? पदार्थाः ये सन्ति, शब्दोपस्थापिताः वाच्याः अर्थाः ये सन्ति, तेषां संसर्गं जनयति। संसर्गो नाम सम्बन्धः, सम्बन्धं जनयति। तेन अखण्डं वाक्यम् उत्पन्नं। रामकर्तृकं वनकर्मकं गमनम्, अखण्डवाक्यार्थः समाप्तं। तात्पर्यवृत्तेः कार्यमेव तावत्। तात्पर्यवृत्तिः यत्र कार्यं कर्तुं न पारयति, गंगायां घोषः इत्यादि वाक्येषु गंगा शब्दः जाह्नवी जलप्रवाहरूपमर्थं प्रतिपादितवान्, घोषः आबीरपल्ली इत्याकारकमर्थं प्रतिपादितवान्। तत्र किं भवति? तात्पर्यवृत्तिः वाक्यार्थम् अन्वयितुं प्रवर्तते, किन्तु योग्यता न दृश्यते। जलप्रवाहः प्रवाहाधिकरणको घोषः इति कर्तव्यं खलु? न भवति, योग्यता नास्ति, अन्वये योग्यता न भवति। योग्यताकाङ्क्षादि अंशत्रयमस्ति खलु, तत्र योग्यता न लभ्यते, वाक्यं न उत्पद्यते। तूष्णीं तिष्ठति, न करोति। किन्तु यदा लक्षण अन्यमर्थं स्थापयति तत्र, तदा वाक्यार्थः, तदा अर्थस्फुरणं। तस्मात् तैः उच्यते वाच्यार्थसंयोजनार्थं तात्पर्यवृत्तिः। किं करोति? संसर्गमात्रे परीक्षीणा। विहितान्वयवादिनः नाम भाट्टाः, मीमांसकाः,
अभिहितान्वयवादिनः अभिहितेषु अर्थेषु अन्वयस्य चिन्तनम् अभिहितान्वयवादः तैः अंगीकृताया तात्पर्यवृत्तिरस्ति तात्पर्याख्या वृत्ति अपि संसर्गमात्रे परीक्षीणान व्यंग्यबोधिनी संसर्गमात्रे परीक्षीणा संसर्गमुत्पाद्य परीक्षीणा जाता एवं वादिनी देवर्षौ पार्श्वे पीतुरधोमुखी लीलाकमलपत्राणि गणयामास पार्वती एवं पार्वती कर्तृक एवं इत्यादि एवं वाक्यार्थः इति उत्पाद्य तात्पर्यवृत्तिः विरता शृंगारादि भावाः ये प्रदीयन्ते तेषां प्रतिपत्तिस्तु न जाता एतत् कुत्र स्पष्टतया अनुभूयते सूर्यः अस्तं प्राप्तवान् इत्यादिषु स्पष्टतया अनुभूयते अस्माभिः तत्र वस्तुरूपध्वनिस्तरे भिन्नः अर्थः दृश्यते सः न संकेतितः इति कारणादेव वाच्यार्थस्य कुक्षौ न अन्तर्भवति तात्पर्यवृत्तिरपि व्यङ्ग्यार्थप्रतिपादनपर्यन्तं प्रवर्तितुं न क्षमते संसर्गप्रतिपादनेन उपक्षीणा सर्वापि वृत्तिः तथैव स्वं स्वं कार्यं कृत्वा उपक्षीणा भवति पुनरुत्थानं न भवति तस्याः बीजाभावात् एवं कारिकायाः सः अर्थं विवृतवान् तुर्यावृत्तिरङ्गीकार्या कुतः अभिधा वाच्यार्थम् उपस्थाप्य विरता अभिधा पुनः शृंगारादि शब्द प्रतिपादनेन शृंगारादि शब्द प्रयोगेणापि शृंगारः प्रतिपादयितुं न शक्यः तदपि प्रदर्शितवान् पुनः लक्षणास्तु इति चेत् लक्षणायाः प्रवृत्तं लक्षणा प्रवृत्तौ बीजं नास्ति बीजं नास्ति गतोस्तमर्कः इत्यत्र लाक्षणिकार्थः अस्तु इति कैश्चिदाग्रहः कृतः पूर्वपक्षिभिः ते उक्तवन्तः गतोस्तमर्कः संध्यावन्दनं कुरु इति अर्थः खलु तर्हि सः कः अर्थः मुख्यार्थो वा न मुख्यार्थः अमुख्यः खलु तर्हि लक्षणं तेषां चिन्तनम् एवमेव मितमस्ति अमुख्यो अर्थो वा तर्हि लक्षणं मुख्यार्थभिन्नो वा तर्हि लक्षणम् एवं तेषाम् आग्रहः मुख्ये अभिधा अमुख्ये लक्षणं समाप्तम् अमुख्यं नाम मुख्यभिन्नम् अमुख्यं तत् शब्ददृष्ट्या मुख्यः अर्थः न इति कारणात् अमुख्यम् इत्यर्थः वक्तृदृष्ट्या विवक्षित एव अर्थः शब्दस्य वाच्यार्थः यः अस्ति ईश्वरेच्छारूप संकेतनिमित्तकः यः अर्थः अस्ति ततः भिन्नः इत्यस्मिन् अर्थे अमुख्यत्वं शब्दस्य मुख्य अर्थस्तु स एव गङ्गादिशब्दप्रयोगे जाह्नवीरूपजलप्रवाह एव मुख्यः तद्भिन्नः अर्थः गङ्गाशब्ददृष्ट्या न मुख्यः वक्तुः दृष्ट्या स एव इष्टः तद्भिन्नम् अमुख्यो वा तर्हि व्यङ्ग्यः लक्ष्य एव भवति एवम् आग्रहेण स्थिताः एतत् नाङ्गीकृतवन्तः भट्टलोल्लटप्रभृतयः केचन पूर्विकाः आसन् कश्मीरीयाः मीमांसकेषु तत्र पक्षद्वयमस्ति प्रधानतया पक्षत्रयमस्ति प्रधानतया पक्षद्वयमेव तत्र भाट्टाः प्राभाकराः इति पक्षद्वये स्थिताः मुरारिः इति कश्चन अन्यः तृतीयः पन्थः इति उच्यते मुरारेः तृतीयः पन्थः इति वाक्यमेव अस्ति
मुरारिः मुरारेस्तृतीयः पन्थाः इति लोकोक्तिरूपेण स्वीक्रियते। इदानीं किं जातं, UPA NDA अन्यदेकम् आगतं चेत् तृतीयः पन्थः। मुरारेस्तृतीयः पन्थः इति वाक्यप्रयोगः तत्र क्रियते। मुरारिः तथा कृतः। प्राभाकरभाट्टयोः कलहस्य मध्ये एव अन्यः पक्षः उत्थापितः अस्ति, भिन्न एव पक्षः, तृतीयः पन्थः। प्राभाकराः कथयन्ति ये भाट्टानां चिन्तनं सम्यक् नास्ति, यतोहि लक्षणावृत्तेरवश्यकता अपि न भवति। गौणी इति भिन्नां वृत्तिं स्वीकृतवन्तः ते पुनः। लक्षणावृत्तेरेव आवश्यकता नास्ति, लक्षणा एव नास्ति। यतोहि वन्ध्यापुत्र एव नास्ति, वन्ध्यापुत्रस्य शिरसि किरीटमस्ति इत्यपि न सम्भवति इति वत्। लक्षणावृत्तिरेव नावश्यकी। भाट्टाः वृथा स्वीकृतवन्तः। लक्षणावृत्तितः भिन्ना काचित् वृत्तिस्ति, गौणीवृत्तिः इत्यङ्गीकृतवन्तः। परमं मौर्ख्यमस्ति इति तेषाम् आशयः। तेषां मते एका एव वृत्तिः अभिधा। वक्तुः यावती विवक्षा भवति तद्विवक्षा प्रतिपादनपर्यन्तम् एका एव वृत्तिः प्रवर्तते। विवक्षितार्थप्रतिपत्तिपर्यन्तम् एका वृत्तिरेव प्रवर्तते। गतोस्तमर्कः इति वाक्यप्रयोगे संध्यावन्दनं कुरु इति अर्थः खलु विवक्षितः अस्ति वक्तुः, तेन अर्थेन सः बालकः प्रेरणीयः अस्ति खलु। तर्हि सः विवक्षितः अर्थः अभिधा एव तावत्पर्यन्तं गत्वा अर्थं प्रतिपादयति। एका एव वृत्तिः पर्याप्तम् इति तेषाम् आशयः। प्रभाकराः तत्पक्षे स्थिताः अन्ये पंडिताः। एतत् किं जातम्, अलङ्कारशास्त्रं नाम शास्त्रमिति बहुभिः पूर्वकालात् अद्य पर्यन्तमपि बहुभिः न स्वीक्रियते। अलङ्कारशास्त्रं शास्त्रमेव न शास्त्राभासः इति। किन्तु किं जातं, साम्प्रदायिकानां पण्डितानां मध्ये मध्याह्नभोजनात् परं कदाचित् किं साहित्यशास्त्रे किमपि अस्ति इति श्रूयते, महर्षिप्रणीतग्रन्थः अस्ति इति श्रूयते इति सम्भाषणं जातं। श्रोत्रियाः सर्वेपि भोजनात् परं तथा जातं, यागात् परं। कः ग्रन्थः इति, नाट्यशास्त्रमिति ग्रन्थः भरतः इति कश्चन महर्षिः कृतवान् इति श्रुतं। महर्षिप्रणीतत्वात् सरि एकवारं द्रष्टुं शक्यम् इति चिन्तितवन्तः। महर्षिप्रणीतत्वम् अस्ति चेदेव स्वीक्रियते, अन्यथा न स्वीक्रियते। श्रोत्रियाः तादृशाः भवन्ति। महर्षिप्रणीतत्वम् अस्ति वा तर्हि स्वीक्रियते, न्यायशास्त्रं महर्षिप्रणीतं तर्हि स्वीक्रियते, किमपि वा उच्यते चिन्ता नास्ति, स्वीक्रियते। ध्वनिकारादीनां ग्रन्थः न स्वीक्रियते मानवमात्रकृतत्वात्। तस्मात् ते किं कृतवन्तः, नाट्यशास्त्रं मध्याह्नकाले तदा तदा परिशीलयितुं प्रारब्धवन्तः। नाट्यशास्त्रस्य मुख्यः अर्थः कः अस्ति, रसः। रस एव। रसादृते न कश्चिदर्थः प्रवर्तते, भरतमुनिः कथयति। रसाध्यायं दृष्टवन्तः, न कश्चित् अर्थः प्रवर्तते। नाट्यशास्त्रस्य वाक्यं तत्। रसादृते न कश्चित् अर्थः प्रवर्तते। अर्थः नाम काव्यम् इत्यादिकं, कलाप्रपञ्चः। काचित् कलाप्रकारः यः कोऽपि न भवति, काव्यं न उत्पद्यते, नाट्यं न सम्भवति, सङ्गीतं न सम्भवति इत्यर्थः।
रसादृते कश्चिदर्थः नैव प्रवर्तते इति तेन उक्तम्। इदानीम् एतत् सम्यगस्ति सम्यगस्ति महर्षिप्रणीतत्वात् सम्यगस्ति इति स्वीकृत्य मीमांसकाः अपि व्याख्यानं प्रारब्धवन्तः, नाट्यशास्त्रव्याख्यानं। बहवः सन्ति, तेषु त्रयः लोचनकारेण उद्धृताः, मुख्याः त्रयः: भट्टरोल्लटः, शङ्कुकः, भट्टनायकः। मीमांसकाः मूलतः। प्राभाकरः पुनः लक्षणादिवृत्तिं न स्वीकुर्वन्ति, अविधा एका एव वृत्तिः इति स्वीकृतवन्तः ते जनाः। ते किं कृतवन्तः, अलङ्कारशास्त्रे अपि किमपि अस्माकं पुस्तकमस्तु इति धिया लघु पुस्तकं कृतवन्तः। मुनिप्रणीतग्रन्थः अस्ति, तस्य व्याख्यानरूपेण केवलं तद्भागे व्याख्यानम्। लोचनकारः तेषां पक्षम् उद्धरति मध्ये मध्ये, ततः अस्माकं लभ्यते तत्सर्वमपि। तत्र ते उक्तवन्तः, किमुक्तवन्तः, यच्च केचिदाहुः इति तेषां पक्षम् उद्धृत्य इदानीं खण्डयति। यच्च केचिदाहुः सोऽयम् इषोरिव दीर्घदीर्घतरोऽभिधा व्यापारः इति। अभिधा व्यापार एव विवक्षितार्थप्रतिपादनपर्यन्तं प्रवर्तते। कथम्? इषुः इव, बाणः इव। बाणः नाम यस्य कस्यचिदपि बाणः न, श्रीरामचन्द्रादीनां बाणः, तादृशः बाणः स्वीकरणीयः। अर्जुनः, कार्तवीर्यार्जुनः, भार्गवराम, भीष्मः, तादृशानां बाणः इति मन्तव्यम्। अस्मादृशां बाणः न एवं गत्वा पतति, तादृशानां बाणः स्वीकरणीयः। बाणप्रयोक्ता यः अस्ति, बाणप्रयोक्ता एतत् लक्ष्यं मया सम्प्रति भेदनीयम् इति सङ्कल्प्य बाणं मुञ्चति। सः बाणः तल्लक्ष्यभेदनपर्यन्तं प्रवर्तते। विघ्नः कोऽपि मध्ये उत्पन्नश्चेत् तं विघ्नमपि भित्त्वा प्रवर्तते, लक्ष्यप्राप्तिपर्यन्तं प्रवर्तते बाणः। रामादीनां बाणः तादृशो बाणः। एकसायकः इति प्रसिद्धः रामः, एकसायकः। आम्रफलम् अस्ति चेत् अस्माभिः शिलाक्षेपः क्रियते, शिला क्षिप्यते, एकवारं क्षिप्यते न लगति, पुनः क्षिप्य, बहुवारं प्रयत्नं कृत्वा ततः परं कार्यं साधयामः। रामः न तथा, एकं बाणं क्षिपति वा, समाप्तम्। एकसायकः। तादृशाः धन्विनः अत्र स्वीकार्याः। तादृशानां धन्विनां बाणस्य व्यापारः कीदृशः? सः लक्ष्यभेदनलक्षणः व्यापारः। एक एव खलु, यदा बाणमोचनं भवति लक्ष्यप्राप्तिपर्यन्तम् एक एव व्यापारः भवति। विघ्नाः मध्ये सम्भवन्तु नाम विघ्नम् अपि भित्त्वा अग्रे प्रवर्तते। अभिधा व्यापारोऽपि तादृशः। विवक्षितार्थप्रतिपत्तिपर्यन्तं सः एव प्रवर्तते। मुख्यार्थबाधः भवतु, किमपि वा भवतु, तमपि पार्श्वे स्थापयित्वा सः गच्छति इति तेषाम् आशयः। इषोः व्यापारः इव अयमपि दीर्घदीर्घतरः। कट् न भवति, वाच्यार्थं प्रतिपाद्य विरतः न भवति। अयं विरतः इति भवद्भिरङ्गीक्रियते, अस्माभिः नाङ्गीक्रियते इति उक्तं तैः। वाच्यार्थं प्रतिपाद्य शब्दः स्टाप् भवति इति भवद्भिरुक्तम्, अस्माभिः नाङ्गीक्रियते, अपलापः। इषोः व्यापार इव दीर्घदीर्घतरोऽभिधा व्यापारः। इषोरिव दीर्घदीर्घतरोऽभिधा व्यापारः। लोचने एतत् कोट् कृतमस्ति। लोचनत एव साक्षात् वाक्यं स्वीकृतवान्। तो हि येषां ग्रन्थाः
उत्तरकालिकपण्डितानां कृते न लब्धाः, लोचनकार्यपर्यन्तं तु लब्धाः। दशमशतकस्य अन्ते एकादशशतकस्य प्रारम्भे आसीत् लोचनकारः। मम्मटः द्वादशशतकीयः। उत्तरकालपण्डितानां सः ग्रन्थः न लब्धः। लोचनकारादपि प्राक्तनाः ते जनाः, भट्टलोल्लटप्रभृतयः। अभिधाये वृत्तिः। आलङ्कारिकेषु अपि मीमांसामूलकाः सन्ति धनिकादयः, धनिकः धनञ्जयः इत्याद्याः सन्ति ते तादृशाः। अभिधा एव वृत्तिः, एका एव वृत्तिः। लक्षणापि नास्ति, व्यञ्जनापि नास्ति इति अङ्गीकृतवन्तः। विशिष्टः सिद्धान्तः तेषां। तदर्थं तस्य पक्षमपि इदानीम् अत्र उपस्थापयति, यच्च धनिकेनोक्तम्। लोचनकारादपि प्राक्तनः, ध्वनिकारात् उत्तरकालिकः, धनिकः, आलोकः इति व्याख्यानं कृतवान्। दशरूपकम् इति दृश्यकाव्यपरक अलङ्कारशास्त्रग्रन्थः। धनञ्जयः तस्य कर्ता, रचयिता। तस्य ग्रन्थस्य, तस्य मूलग्रन्थापेक्षया व्याख्याग्रन्थः तीक्ष्णः अस्ति। व्याख्याग्रन्थः कृतः धनिकेन। धनिकः तत्र प्रतिपादयति, चतुर्थपरिच्छेदे अन्ते प्रतिपादयति, व्यञ्जनां खण्डयति। तात्पर्य अव्यतिरेकाच्च व्यञ्जकत्वस्य न ध्वनिः यावत् कार्यप्रसारित्वात् तात्पर्यं न तुलाधृतं। तैः धनिकादिभिः तात्पर्यवृत्तिः इति काचित् वृत्तिः स्वीक्रियते। अभिधापि न, अभिधापि नास्ति सा वृत्तिः, तात्पर्यवृत्तिः। भिन्नं नाम तात्पर्यवृत्तिः किं करोति? यावत् कार्यप्रसारिणी अस्ति, कार्यं यावदस्ति तावत्पर्यन्तं प्रवर्तते। कार्यं नाम किम्? अत्र वक्तृविवक्षितार्थप्रतिपादनमेव कार्यम्। वक्तृविवक्षितार्थप्रतिपादनपर्यन्तं सा एका एव वृत्तिः प्रवर्तते। हनुमान् यथा समुद्रोल्लङ्घनं कृतवान्, विघ्नः उत्पन्नः मध्ये मध्ये, अपसारे गच्छति, एकाकी एव। भिन्नः हनुमान् गतवान्, पर्वतः एवमागतवान्, इदानीं भिन्नः हनुमान्। सुरसा गतवती, इतः परं भिन्नः हनुमान्। एवं तु नास्ति, एक एव हनुमान् विघ्नान् दूरीकुर्वाण अग्रे अग्रे प्रवर्तते इति तेषां नयः। एका एव तात्पर्यवृत्तिः। तस्मात् तात्पर्यवृत्तिः कदाचित् अभिधा, कदाचित् लक्षण, कदाचित् व्यञ्जन, अपरा कापि वृत्तिः भवद्भिः अन्विष्टा अस्ति चेत् सापि भवति यावत् कार्यप्रसारित्वात्। किञ्चन इति वृत्तिमङ्गीकरोतु, तदपि अन्तर्भवति अत्रैव। किञ्चन भवतु, नवीना वृत्तिः, तदपि अन्तर्भवति। कुतः? यावत् कार्यप्रसारित्वात्। यावत् कार्यप्रसारित्वमेव धनिकादिभिरङ्गीकृतायाः तात्पर्यवृत्तेः स्वरूपं। यावत् कार्यप्रसारित्वमेव स्वरूपम्। तस्मात् सः कथयति, ध्वनिः नाम ध्वननौ व्यापारः। पञ्च अर्थाः सन्ति खलु ध्वनेः। ध्वननं ध्वनिः, व्यञ्जना व्यापारः अपि ध्वनिः। सः ध्वनिः अत्र स्वीकार्यः। तात्पर्य अव्यतिरेकात्, तात्पर्यतः अभिन्नत्वात् व्यञ्जकत्वं
व्यञ्जनावृत्तेः ध्वनिः इति व्यवहारः न कर्तव्यः। व्यञ्जकत्वस्य नाम व्यञ्जनायाः ध्वनिः इति व्यवहारः न युक्तः। किमर्थं? यावत् कार्यप्रसारित्वा तात्पर्यं न तुलाधृतं। तुलाधृतं नाम तुलितं, कंपेर्ड इत्यर्थः। तुलाधृतं नास्ति। तात्पर्यं यदस्ति तत् व्यञ्जनया साकम् एतत् समानमिति वक्तुं न शक्यम् इत्यर्थः। यतोहि बहुकार्यं करोति खलु तात्पर्यं। वाच्यस्तरे स्थित्वा तमर्थं प्रतिपादयति, लक्ष्यस्तरे स्थित्वा तमर्थं प्रतिपादयति, व्यङ्ग्यस्तरे स्थित्वा तमपि अर्थं प्रतिपादयति। तस्मात् तात्पर्यवृत्तेः कुक्षौ एतत् वृत्तित्रयमपि अन्तर्भवति। तात्पर्यं तुलाधृतं नाम कंपेर्ड नाम तुलितं न भवति। तुला नाम एतदुच्यते खलु, तुला तुलाधृतं न भवति। अर्थात् तत् तेन उपमिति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 मि
सर्वाः वृत्तिः आत्मनि अन्तर्भावयति। एका एव वृत्तिः स्वीकार्या पर्याप्तं। सम्यक् अस्ति खलु? बहु सम्यक् अस्ति। एका एव वृत्तिः पर्याप्तम् इति धनिकः स्वव्याख्याग्रन्थे उक्तवान्। अग्रे पश्यामः।